श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। यावज्जानामि वैदेहीं यदि जीवति मानवा यावज्जानामि वैदेहीं यदि जीवति मानवा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां यावज्जानामि वैदेहीं यदि जीवति मानवा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः। अनेन रूपेण मया न शक्या रक्षसां पुरी अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता वञ्चनीया मया सर्वे जानकीं परिमार्गता उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् तां
तादृशीं दृष्ट्वा तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः दुराधर्षां सुरासुरैः तां पुरीं तादृशीं दृष्ट्वा तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः दुराधर्षां सुरासुरैः हनुमान्श्चिन्तयामास हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः विनिश्वस्य मुहुर्मुहुः हनुमान्श्चिन्तयामास हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः विनिश्वस्य मुहुर्मुहुः तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयम् केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् मैथिलीं जनकात्मजाम् केनोपायेन पश्येयम् केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना रावणेन दुरात्मना अदृष्टो राक्षसेन्द्रेण अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना रावणेन दुरात्मना केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः रामस्य विदितात्मनः न विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः रामस्य विदितात्मनः एकाम् एकश्च पश्येयम् एकामेकश्च पश्येयम् रहिते जनकात्मजाम् रहिते जनकात्मजाम् एकाम् एकश्च पश्येयम् एकामेकश्च पश्येयम् रहिते जनकात्मजाम् रहिते जनकात्मजाम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः एकामेकश्च पश्येयम् रहिते जनकात्मजाम् भूताश्चार्था विपद्यन्ते भूताश्चार्था विपद्यन्ते देशकालविरोधिताः देशकालविरोधिताः भूताश्चार्था विपद्यन्ते भूताश्चार्था विपद्यन्ते देशकालविरोधिताः देशकालविरोधिताः विक्लवं दूतमासाद्य विप्लवं दूतमासाद्य तमः सूर्योदये यथा तमः सूर्योदये यथा विक्लवं दूतमासाद्य विप्लवं दूतमासाद्य तमः सूर्योदये यथा तमः सूर्योदये यथा भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विप्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते निश्चितापि न शोभते अर्थानर्थान्तरे बुद्धिः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते निश्चितापि न शोभते घातयन्ति हि कार्याणि घातयन्ति हि कार्याणि दूताः पण्डितमानिनः दूता पण्डितमानिनः घातयन्ति हि कार्याणि घातयन्ति हि कार्याणि दूताः पण्डितमानिनः दूता पण्डितमानिनः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते घातयन्ति हि कार्याणि दूता पण्डितमानिनः न विनश्येत्
विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् वैक्लव्यं न कथं भवेत् वैक्लव्यं न कथं भवेत् न विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् वैक्लव्यं न कथं भवेत् वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा कथं नु न भवेत् वृथा लङ्घनं च समुद्रस्य लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा कथं नु न भवेत् वृथा न विनश्येत् कथं कार्यम् वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा मयि दृष्टे तु रक्षोभिः मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः रामस्य विदितात्मनः मयि दृष्टे तु रक्षोभिः मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः रामस्य विदितात्मनः भवेद् व्यर्थमिदं कार्यम् भवेद् व्यर्थमिदं कार्यम् रावणानर्थमिच्छतः रावणानर्थमिच्छतः भवेद् व्यर्थमिदं कार्यम् भवेद् व्यर्थमिदं कार्यम् रावणानर्थमिच्छतः रावणानर्थमिच्छतः मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद् व्यर्थमिदं कार्यम् रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अविज्ञातेन राक्षसैः न हि शक्यं क्वचित् स्थातुम् न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अविज्ञातेन राक्षसैः अपि राक्षसरूपेण अपि राक्षसरूपेण किमुतान्येन केनचित् किमुदान्येन केनचित् अपि राक्षसरूपेण अपि राक्षसरूपेण किमुतानेन केनचित् किमुदान्येन केनचित् न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुदान्येन केनचित् वायुरप्यत्र नाज्ञातः वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम चरेदिति मतिर्मम वायुरप्यत्र नाज्ञातः वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम चरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चित् न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् राक्षसानां बलीयसाम् न ह्यस्त्यविदितं किञ्चित् न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् राक्षसानां बलीयसाम् वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः स्वेन रूपेण संवृतः इहाहं यदि तिष्ठामि इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः स्वेन रूपेण संवृतः विनाशम् उपयास्यामि विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते भर्तुरर्थश्च हीयते विनाशम् उपयास्यामि विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते भर्तुरर्थश्च हीयते इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः रजन्यां ह्रस्वतां गतः तदा
तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामभिगमिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वम् द्रक्ष्यामि जनकात्मजाम् विचिन्वन् भवनं सर्वम् द्रक्ष्यामि जनकात्मजाम् रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वम् द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्याम् सुविभक्त महापथाम् प्रविवेश पुरीं रम्याम् सुविभक्त महापथाम् प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्याम् सुविभक्त महापथाम् प्रासादमाला वितताम् स्तम्भै काञ्चन राजतैः प्रासादमाला वितताम् स्तम्भै काञ्चन राजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमाम्
शातकुम्भमयैर्जालैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमा गन्धर्वनगरोपमाम् प्रासादमाला विदताम् सम्भै काञ्चनराजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमा सप्तभौमाष्टभौमैश्च सप्तभौमाष्टभौमैश्च सददर्श महापुरीं सददर्श महापुरीं सप्तभौमाष्टभौमैश्च सप्तभौमाष्टभौमैश्च सददर्श महापुरीं सददर्श महापुरीं तलैस्फाटिकसङ्कीर्णैः तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः कार्तस्वरविभूषितैः तलैस्फाटिकसङ्कीर्णैः तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः कार्तस्वरविभूषितैः सप्तभौमाष्टभौमैश्च सददर्श महापुरीं तलैस्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः मुक्ताजालविराजितैः वैडूर्यमणिचित्रैश्च वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः मुक्ताजालविराजितैः तलैशुशुभिरेतानि तलैशुशुभिरेतानि भवनान्यत्र रक्षसाम् भवनान्यत्र रक्षसाम् तलैशुशुभिरेतानि तलैशुशुभिरेतानि भवनान्यत्र रक्षसाम् भवनान्यत्र रक्षसाम् वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः तलैशुशुभिरेतानि भवनान्यत्र रक्षसाम् काञ्चनानि विचित्राणि काञ्चनानि विचित्राणि तोरणानि च रक्षसाम् तोरणानि च रक्षसाम् काञ्चनानि विचित्राणि काञ्चनानि विचित्राणि तोरणानि च रक्षसाम् तोरणानि च रक्षसाम् लङ्कामुद्योतयामासुः लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् सर्वतः समलङ्कृताम् लङ्कामुद्योतयामासुः लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् सर्वतः समलङ्कृताम् काञ्चनानि विचित्राणि तोरणानि च रक्षसाम् लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्याम् अद्भुताकाराम् अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः दृष्ट्वा लङ्का महाकपिः अचिन्त्याम् अद्भुताकाराम् अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः दृष्ट्वा लङ्का महाकपिः आसीद् विषण्णो हृष्टश्च आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः आसीद् विषण्णो हृष्टश्च आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः वैदेह्या दर्शनोत्सुकः अचिन्त्याम् अद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डरो विद्धविमानमालिनीम् स पाण्डरो विद्धविमानमालिनीम् महार्घजाम्बूनदजालतोरणाम् महार्घजाम्बूनदजालतोरणाम् स पाण्डरोद्विद्धविमानमालिनीम् स पाण्डरो विद्धविमानमालिनीम् महार्घजाम्बूनदजालतोरणाम् महार्घजाम्बूनदजालतोरणाम्
यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् सपाटलोद्विग्धविमानमालिनीं महागजाम्बूनदजालतोरणाम् यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठते नैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानम् ददर्श चन्द्रं स कपिप्रवीरः कोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे निशागमप्रतीक्षा नाम द्वितीयः सर्गः श्रीहरये नमः जानकीकान्तस्मरणम् जय जय राम राम।